ओं प्रकृत्यै नमः, विकृत्यै नमः, विद्यायै नमः, सर्वभूतहितप्रदायै नमः, श्रद्धायै नमः, विभूत्यै नमः, सुरभ्यै नमः, परमात्मिकायै नमः, वादे नमः, पद्मालिकायै नमः, शुचिके नमः, स्वाहायै नमः, सुधायै नमः, धन्यायै नमः, हिरण्मय्यै नमः, लक्ष्मी नमः, नित्यपुष्टायै नमः, विभावर्यै नमः, आदित्यै नमः, दित्यै नमः, दीप्तायै नमः, वसुधायै नमः, वसुधारिण्यै नमः, कमलायै नमः, कान्तायै नमः, कामाक्ष्यै नमः, क्षीरोधसम्भवायै नमः, अनुग्रहप्रदायै नमः, बुद्धके नमः, अशोकायै नमः, हरिवल्लभायै नमः। वनस्पतिरसोत्पन्ना गन्धाढ्यः समनोहरः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। गोदेवताभ्यो नमः। धूपमाग्रापयामि, आचमनीयं समर्पयामि, प्रत्यक्षदीपं दर्शयामि, आचमनीयं समर्पयामि। भूर्भुवः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। वत्सैदगोमातरे नमः। कर्पूरदीपं दर्शयामि, आचमनीयं समर्पयामि, रक्षां धारयामि। ॐ हराम्। ॐ ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। अश्वरूपहयग्रीवाय नमः। ध्यायामि, आवाहयामि, आसनार्थं पुष्पाणि समर्पयामि। हयग्रीवाय नमः, महाविष्णवे नमः, केशवाय नमः, मधुसूदनाय नमः, गोविन्दाय नमः, पुण्डरीकाक्षाय नमः, विष्णवे नमः, विश्वम्भराय नमः, हरगे नमः, आदित्याय नमः, सर्वभागेशाय नमः, सर्वाधाराय नमः, सनातनाय नमः, निराधाराय नमः, निराकाराय नमः, निरीशाय नमः, निरुपद्रवाय नमः, निरञ्जनाय नमः, निष्कलङ्गाय नमः, नित्यतृप्ताय नमः, निरामयाय नमः, चिदानन्दमयाय नमः, साक्षिणे नमः, शरण्याय नमः, सर्वदायकाय नमः, श्रीमते नमः, लोकत्रिकाधीशाय नमः, शिवाय नमः, सारस्वतप्रदाय नमः, वेदोद्धत्रे नमः, वेदनिधये नमः, वेदवेद्याय नमः, पुरातनाय नमः, पूर्णाय नमः, पूरयित्रे नमः, पुण्याय नमः, पुण्यकीर्तये नमः, परात्पराय नमः, परमात्मने नमः, परस्मै ज्योतिषे नमः, परेशाय नमः, पारगाय नमः, पराय नमः, सर्ववेदात्मकाय नमः, विदुषे नमः, वेदवेदाङ्गपारगाय नमः, सकलोपनिषद्वेद्याय नमः, निष्कलाय नमः, सर्वशास्त्रकृते नमः, अक्षमालाज्ञानमुद्रायुक्तहस्ताय नमः, वरप्रदाय नमः, पुराणपुरुषाय नमः, श्रेष्ठाय नमः, शरण्याय नमः, वरप्रदाय नमः, पुराणपुरुषाय नमः, श्रेष्ठाय नमः, शरण्याय नमः, परमेश्वराय नमः, शान्ताय नमः, दान्ताय नमः, जितक्रोधाय नमः, जितामित्राय नमः, जगन्मयाय नमः, जन्ममृत्युहराय नमः, जीवाय नमः, जगताय नमः, जाड्यनाशनाय नमः, जपप्रियाय नमः, जपस्तुत्याय नमः। वनस्पतिरसोत्पन्ना गन्धाढ्यः समनोहरः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। धूपमाग्रापयामि, आचमनीयं समर्पयामि। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। अश्वरूपहयग्रीवाय नमः।